So it's been quite a long time since I've been learning Bhagavad Gita slokas, and I'm going to recite it to you. But first I'm going to say a prayer and then we'll start with the slokas. Vasudeva Sutam Devam Kamsa Chanura Mardanam Devaki Paramanandam Krishna Vande Jagat Gurum Gurur Brahma Gurur Vishnu Gurur Devo Maheshwarah Guru Sakshat Parabrahma Tasmai Shri Gurave Namah. Now let's start with the slokas. I'm going to recite slok 12 from 9th adhyay to the 10th adhyay first slok. So let's start. Mokhasha Mokha Karmanu Mokha Jnana Vichaitasah Rakshasima Surinchaiva Prakratim Mohinishyatah Mahatmanastu Mam Partha Daivin Prakratimashyatah Vajantyananya Manaso Gnatva Bhuta Dimavyayam Satatam Kirtayanto Mai Yatantascha Drudhavritah Namasyantascha Mam Bhaktya Nityukta Upasate Jnana Yagnena Chapyanyai Yajanto Mam Upasate Ekatvena Pritatvena Bahudha Vishvato Mukham Aham kraturahai yajna swadaham aham aushadam Mantroham aham evajya maham agniraham hutam Pitahamasya jagato mata dhata pitamaha Vedyam pavitramukara ruksama yajurevacha Gatir bharta prabhusakshi nevasasharana surat Prabhavah pradesthanan nidhanam bijam avyam तपाम्यहमहो वर्षन् निग्रुणामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चहमर्जुन त्रैविद्या मां सोमपास्फूत पापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ति ते पुण्यमासाद्य सुरेन्द्रलोक मश्नन्ति दिव्यादिविदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यै मर्त्युलोकं विशन्ति एवं त्रैधर्म मनुप्रपन्ना गता गतं काम कामा लभन्ते अनन्यश्चिन्तयन्तो मयि ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमो वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्वितः तेऽपि मामेव कौन्तेय यजन्ते विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम अभिजानन्ति तत्त्वेन तश्चवन्ति ते यान्ति देववृता देवान् पितृन् यान्ति पितृवृतः भूतानि यान्ति भूतेज्या यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तु यै यो मे भक्त्या प्रयच्छति तदहं भक्त्युपरितमस्नामि प्रयतात्मनः यत्करोषि यदस्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्करुष्व मदर्पणम् शुभाशुभ फलैरेवं मोक्ष्यसे कर्म बन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो माम् पश्यसि सम्मोह सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदराचारो भजते माम् अनन्यभा साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वचान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वेश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्ततः अनित्यं सुखं लोकमिमं प्राप्य भजस्व मम मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैव मात्मानं मत्परायणः ॐ श्री परमात्मने नमः अथ दशमोऽध्यायः श्री भगवान् वाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यय थैंक यू सो आई होप यू लाइक माय स्मॉल एफर्ट And for that, please like this video and please do not forget to like my video and subscribe to my channel Everyday Reviews by Vihan Kalia.